अथ दशरथकृत शनिस्तोत्रम् विनियोगः। अस्य श्रीशनैश्चरस्तोत्रस्य दशरथऋषिः शनैश्चरो देवता तिष्ठुपछन्दः शनैश्चरप्रीत्यर्थे जपे विनियोगः। ॐ शं शनिश्चराय नमो नमः। दशरथ उवाच को नोऽन्तको रौद्रायमोऽथ बभ्रू कृष्ण शनि पिङ्गलमन्दशौरी नित्यङ्गस्मितो यो हरते च वीरां तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्यास्तये कीटपतङ्गमीड पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशास्तदुर्गानि वनानि यत्र सेनानिवेशापुरपत्तनानि पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलेन वौर्मेन गुडान्नदाने लोहेन नीलाम्बरदानतो वा प्रणति मन्त्रे निजवासरेय च तस्मै नमः श्रीरविनन्दनाय। प्रयागकुले यमुनातटे वा सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः रविनन्दनाय। अन्यप्रदेशात् सुगृहो प्रविष्ट तदीयवारे स नरः सुखी स्यात् गृहादगतो यो न पुनः प्रयाति तस्मै नमः रविनन्दनाय। सृष्टा स्वयंभूभुवनत्रयस्थ आता हरिशो हस्ते पिनाकी एकः त्रिधाङ्गृगयजो श्याममूर्ति तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। को नस्थकपिङ्गलो बभ्रू कृष्णो रौद्रान्तको यमः शौरिः शनैश्चरो मन्द पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरः कृता पीडा न कदाचित् भविष्यति। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमो नमः। हर हर महादेव।